सौराष्ट्रदेशे वसुधावकाशे ज्योतिर्मयौ चंद्रकलावतंसं भक्तिप्रदानाय कृतावतारं तं सोमनाथं चरणं प्रपद्ये श्रीशैलशृंगे विविध प्रसंगे शेषाद्रिशृंगेपि तदा वसन्तम् तमर्जुनं मल्लिकपूर्वमेनं नमामि संसार समुद्रसेतुम् अवंतिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानां अकालमृत्योपरिरक्षणार्थं वंदे महाकाल महं सुरेशं कावेरिका नर्मदयोपवित्रे समागमे सज्जनतारणाय सदैव मान्धात्र पुरे वसन्ता ओंकारमीशं शिवमेकमीडे पूर्वोत्तरे पारलिकाभिधाने सदाशिवं तं गिरिजासमेतं सुरासुराधितपादपद्मौ श्रीवैद्यनाथं सततं नमामि अमर्धसंज्ञे नगरे च रम्ये विभूषिताङ्गं विविधैश्च भोगैः सद्भुक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं चरणं प्रपद्ये सानन्दमानन्दवने वसन्ता मानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं चरणं प्रपद्ये योडाकिनी शाकिनिका समाजे निषेव्यमाणा पिशिताशनैश्च सदैव भीमादिपदप्रसिद्धं तं शंकरं भक्तिहितं नमामि श्रीताम्रपर्णी जलराशियोगे निबध्यसेतुं निशिबिल्वपत्रैः श्रीरामचन्द्रेण समर्चितं तं रामेश्वराख्यं सततं नमामि सिंहाद्रिपार्श्वेऽपि तटे रमन्तं गोदावरीतीरपवित्रदेशे यद्दर्शनात् पातकजातनाशा प्रजायते त्रयम्बकमीशमीडे हिमाद्रिपार्श्वेऽपि तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैरक्षमहोरगाद्यैः केदारसंज्ञं शिवमीशमीडे येलापुरी रम्यशिलालयैस्मी समुल्लसन्तं त्रिजगद्वरेण्यं वन्दे महोदारतरस्वभावं सदाशिवं तं धिषणेश्वराख्यम्
एतानि लिंगानि सदैवमत्याः पत्रपतन्तो मलमानसाच्छा ते पुत्रपौत्रश्च धनैरुदारै सत्कीर्तिबाजा सुखिनो भवन्ति सत्कीर्तिबाजा सुखिनो भवन्ति इति श्रीमच्चंकरभगवत्पादकृतं द्वादशलिंगस्तोत्रं संपूर्णं। सौराष्ट्रदेशे वसुधावकाशे ज्योतिर्मयं चंद्रकलावतंसं भक्तिप्रदानाय कृतावतारं तं सोमनाथं चरणं प्रपद्ये। श्रीशैलशृंगे विविध प्रसंगे शेषाद्रिशृंगेपि सदा वसन्तं तमर्जुनं मल्लिकपूर्वमेनं नमामि संसार समुद्रसेतुं। अवंतिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानां अकालमृत्योपरिरक्षणार्थं वंदे महाकाल महं सुरेशं। कावेरिका नर्मदयोपवित्रे समागमे सज्जनतारणाय सदैव मान्धात्र पुरे वसन्ता ओंकारमीशं शिवमेकमीडे। पूर्वोत्तरे पारलिकाभिधाने सदाशिवं तं गिरिजासमेतं सुरासुराधितपादपद्मौ श्रीवैद्यनाथं सततं नमामि। अमर्धसंज्ञे नगरे च रम्ये विभूषिताङ्गं विविधैश्च भोगैः सद्भुक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं चरणं प्रपद्ये। सानन्दमानन्दवने वसन्ता मानन्दकन्दं हतपापबृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं चरणं प्रपद्ये। योडाकिनी शाकिनिका समाजे निषेव्यमाना पिशिताशनैश्च सदैव भीमादिपद प्रसिद्धं तं शंकरं भक्तिहितं नमामि। श्रीताम्रपर्णी जलराशियोगे निबध्य सेतुं निशिबिल्वपत्रैः श्रीरामचंद्रेण समर्चितं तं रामेश्वराख्यं सततं नमामि। सिंहाद्रिपार्श्वेऽपि तटे रमन्तं गोदावरी तीर पवित्र देशे यद्दर्शनात् पातकजातनाशा प्रजायते त्रयम्बकमीशमीडे।
ఇమాద్రి పార్శ్వే పితటే రమంతం సంపూజ్యమానం సతతం మునీంద్రై సురాసురై రక్షమహోరగాద్యై కేదార సంజం శివమీశమీడే ఏలాపురీ రమ్య శిలాలయైస్మి సముల్ల సంతం త్రిజగద్వరేణ్యం వందే మహోదారతర స్వభావం సదాశివం తం దిషణేశ్వరాఖ్యం ఏతాని లింగాని సదైవ మర్త్యాః పత్రపతంతో మలమానసాచ్ఛా తే పుత్ర పౌత్రశ్చ ధనైరుదారై సత్కీర్తి బాజా సుఖినో భవంతి సత్కీర్తి బాజా సుఖినో భవంతి ఇతి శ్రీమచ్చంకర భగవత్పాదకృతం ద్వాదశలింగ స్తోత్రం సంపూర్ణం.